हरिओम। सर्वेभ्यो नमो नमः। वाचन श्रृंखला में मेघदूत भाग 1 में आपने 1 से लेकर 35 श्लोक तक का श्रवण किया था। भाग 2 मेघदूतम पूर्व मेघ में 36 से लेकर के 67 श्लोक तक आप यहाँ श्रवण करेंगे। ओम जालोद्गीर्णैः उपचितवपुः केशसंस्कारधूपैः बन्धुप्रीत्या भवनशिखिभिः दत्तनृत्योपहारः हर्मिष्वस्याः कुसुमशुरभिष्वध्वखेदं नयेथा लक्ष्मीं पश्यन् ललितवनिता पादरागाङ्कितेषु भर्तुः कण्ठच्छविरिति गणैः सादरं वीक्ष्यमाणः पुण्यं यायास्त्रिभुवनगुरोर्धाम चण्डीश्वरस्य धूतोद्यानं कुवलयरजो गन्धिभिः गन्धवत्या स्तोयक्रीडा निरतयुवति स्नानतेक्तैर्मरुद्भिः अप्यन्यस्मिन् जलधर महाकालमासाद्यकाले स्थातव्यं ते नयनविषयं यावदत्येति भानुः कुर्वन् सन्ध्या बलिपटहतां शूलिनः श्लाघनीयाम् आमन्त्राणां फलं विकलं लप्स्यते गर्जितानां पादन्यासैः क्वडितरशना तत्र लीलावधूतैः रत्नक्षाया खचितवलिभिश्चामरैः क्लान्तहस्ताः वेश्यास्तत्त्वतो नखपदसुखान् प्राप्य वर्षाग्रबिन्दून् आमुख्यन्ते त्वयि मधुकर श्रेणीदीर्घान् कटाक्षान् पश्चादोच्चैः भुजतरुवनं मण्डलेनाभिलीनः सान्ध्यं तेजः प्रतिनवजपा पुष्परक्तं दधानः नृत्यारम्भे हरपशुपतिरार्द्रनागाजिनेख्यां शान्तोद्वेगस्तमितनयनं दृष्टभक्तिर्भवान्या गच्छन्तीनां रमणवसतिं योषितां तत्र नक्तं रुद्धालोके नरपतिपथे शोचिभेद्यैस्तमोभिः सौदामन्या कनकनिकषा स्निग्धया दर्शयोर्विं तोयोत्सर्गस्तनितमुखरो मास्मभो विक्लवास्ताः तां कस्याञ्चिद्भवनबलवौ सुप्तपारावतायां नीत्वा रात्रिं चिरविलसनात् खिन्नविद्युत्कलत्रः दृष्टे सूर्ये पुनः अपि भवान् वाहयेदध्वशेषं मन्दायन्ते न खलु सुहृदाम् अभ्युपेतार्थकृत्याः तस्मिन् काले नयनसलिलं योषितां खण्डितानां शान्तिं नेयं प्रणयिभिरतो वर्त्म्यभानोस्त्यजाशुः प्रालेयाश्रं कमलवदनात् सोऽपि हर्तुं नलिन्याः प्रत्यावृत्तस्त्वयि कररुधे स्यादनल्पाभ्यसूयः गम्भीरायाः पयसि सरितश्चेतशिव प्रसन्ने छायात्मापि
प्रकृतिषु भगो लप्स्यते ते प्रवेशम् तस्मादस्याः कुमुदविशदान् अर्हसि त्वं न धैर्यान् मोघीकर्तुं चटुलशफरोद्वर्तन प्रेक्षितानि तस्या किञ्चित् करधृतमिव प्राप्तवानीरशाखं हृत्वा नीलं सलिलवसनं मुक्तोरोधो नितम्बम् प्रस्थानं ते कथमपि सखे लम्बमानस्य भावी ज्ञाता स्वादो विवृतजघनां को विहातुं समर्थः ज्ञाता स्वादो विवृतजघनां को विहातुं समर्थः त्वन्निस्यन्दोक्ष्वसितवसुधा गन्धसम्पर्करम्यः श्रोतोरन्ध्रध्वनितसुभगं दन्तिभिः पीयमानः नीचैर्वास्यत् उपजिगमिषोर्देवपूर्वं गिरिं ते शीतो वायुः परिणमयिता कानकोदुम्बराणां तत्र स्कन्दं नियतवसतिं पुष्पमेघीकृतात्मा पुष्पासारैः स्नपयतु भवान् व्योमगङ्गाजलार्द्रैः रक्षाहेतोर्नवशशिवृता वासवीनां चमूनाम् अत्यादित्यं हुतवः मुखे संभृतं तद्धितेजः ज्योतिलेखावलयगलितं यस्य बर्हं भवानी पुत्रप्रेम्णा कुवलयदलप्रापिकर्णे करोति धौतापाङ्गं हरसशिरुचा पावकेस्तं मयूरं पश्चादद्रिग्रहणगुरुभिः गर्जितैः नर्तयेथाः आराध्यैनं सरवणभवं देवमुल्लिङ्घिताध्वा सिद्धद्वन्द्वैः जलकणभयात् वीणिभिः मुक्तमार्गः व्यालम्बेथा सुरभितनया लम्भजां मानयेष्यन् श्रोतोमूर्त्या भुवि परिणतां रन्ति देवस्य कीर्तिं त्वय्या दातुं जलमवनते सारङ्गिणो वर्णचौरे त्वय्या दातुं जलमवनते सारङ्गिणो वर्णचौरे तस्या सिन्धोः पृथुमपि तनुं दूरभावात् प्रवाहम् प्रेक्षिष्यन्ते गगनगतयो नूनमावर्जदृष्टिः एकं मुक्ता गुणमिव भुवः स्थूलमध्येन्द्रनीलं तामुत्तीर्य व्रजपरिचित भ्रूलता बिभ्रमाणां पक्ष्मोच्छेपादुपरि विलसत् कृष्णसारप्रभाणां कुन्दक्षेपानुगममधुकर श्रीमुषामात्मबिम्बं कुन्दक्षेपानुगममधुकर श्रीमुषामात्मबिम्बं पात्रीकुर्वन् दशपुरवधू नेत्रकौतूहलानां ब्रह्मावर्तं जनपदमथक्षायया गाहमानः क्षेत्रं छत्रप्रधनपिशूनं कौरवं तद्भजेथा
राजन्यानां सितसरसतैः यत्र गाण्डीव धन्वा धारापातैस्त्वमिव कमलान्यभ्यवर्षन् मुखानि हित्वा हालामभिमतरसां रेवतीलोचनाङ्कां बन्धुप्रीत्या समरविमुखो लाङ्गलीयाः शिशेवे कृत्वा तासाम् अभिगममपां सौम्यसारस्वतीनाम् अन्तःशोद्धस्त्वमपि भविता वर्णमात्रेण कृष्णः तस्माद् गच्छेह अनुकनखलं शैलराजावतीर्णां जह्नोः कन्या सागरतनय स्वर्गसोपानपङ्क्तिं गौरीवक्त्रभ्रुकुटिरचनां या विहस्येव फेनैः शम्भुः केशग्रहणमकरोदिन्दुलग्नोर्मिहस्ता तस्याः पातुं सुरगज इव व्योम्नि पश्चार्धलम्बि त्वं चेदश्च तस्याः पातुं सुरगज इव व्योम्नि पश्चार्धलम्बि त्वं चेदस्फटिकविशदं तर्कयेभिः तस्याः पातुं सुरगज इव व्योम्नि पश्चार्धलम्बि त्वं चेदस्फटिकविशदं तर्कयेस्तीर्यगम्भः संसर्पन्त्या सपदि भवतः श्रोतमेख्याययासौ स्यादस्थानोपगतय यमुना सङ्गमेवाभिरामाम् आसीनानां सुरभितशिलं नाभिगन्धैः मृगाणां तस्या एव प्रभवमचलं प्राप्य गौरं तुषारैः वक्षस्य ध्वस्रमविनयने तस्य शृङ्गे निषण्णः शोभां शुभ्रत्रिनयनवृषोत्खातपङ्कोपमेयां तं चिद्वायौ सरति सरलस्कन्धसङ्घट्टजन्मा बाधितोल्काक्षपितचमरि बालभारोदवाग्निः अर्हस्येनं समयितुमलं वारिधारासहस्रैः आपन्नार्ति प्रशमनफला शम्पदो ह्युत्तमानाम् एषनरम्भोत्पतनरभसा स्वाङ्गभङ्गाय तस्मिन् मुक्ताध्वानं सपदि सर्वा लङ्घयेयुर्भवन्तं तान् कुर्वीथास्तु मूलकर्का वृष्टिपातावकीर्णान् केवानः स्युः परिभवपदं निष्फलारम्भयत्ना तत्र व्यक्तं द्रिसदि चरण न्यासधर्मेन्दुमौलेः सस्वत्सिद्धैः उपचितबलिं भक्तिनम्रः परीयाः यस्मिन् दृष्टे करणविगमात् ऊर्ध्वमुद्धूतपापाः कल्पिष्यन्ते स्थिरगणपद प्राप्तये श्रद्धधाना शब्दायन्ते मधुरमलिनैः कीचकाः पूर्यमाणाः संसक्ताभिस्त्रिपुरविजयो गीयते किन्नरीभिः
निह्रादस्ते मूरज इव चेत्कन्दरेषु ध्वनिः स्यात् संगीतार्थो ननु पशुपतिस्तत्र भावी समग्रः प्रालेयाद्रेः उपतटमतिक्रम्यतांस्तान् विशेषान् हंसद्वारं भृगुपति यशो वर्त्मयत्क्रौञ्चरन्ध्रं तेनोदीचिं दिशमनुसरेस्तीर्यगायां शोभिः श्यामः पादो बलिनियमना अभ्युद्यत्यस्यैव विष्णुः श्यामः पादो बलिनियमना अभ्युद्यतस्य श्यामः पादो बलिनियमना अभ्युद्यत्यस्यैव विष्णोः गत्वा चोर्ध्वं दशमुखभुजोच्छ्वासितप्रस्थसन्धेः कैलासस्य त्रिदशवनिता दर्पणस्यातिथिः स्याः शृङ्गोच्छायैः कुमुदविशदैः यो विततिस्थितः खं राशिभूतः प्रतिदिनमिव त्र्यम्बकस्याट्टहासः उत्पश्यामि त्वयि तटगति स्निग्धभिन्नाञ्जनाभेः सद्यः कृद्विरदशनच्छेदगौरस्य तस्य शोभामद्रेस्तिमितनयन प्रेक्षणीयां भवेत्रीम् अंसन्यास्ते सति हलभृतो मेचके वाससीव हित्वा तस्मिन् भुजगवलयं शम्भुना दत्तहस्ता क्रीडाशैले यदि च विचरेत् पादचारेण गौरी भङ्गिभक्त्या विरचितवपुः स्तम्भितान्तर्जलौघः सोपानत्वं कुरु मणितटा रोहणायाग्रयायि तत्रावश्यं वलयकुलिशोद्घट्टनोद्गीर्णतोऽयं निस्यन्ति त्वां सुरयुवतयो यन्त्रधारा गृहत्वं ताभ्यो मोक्षस्तव यदि सखि धर्मलब्धस्य न स्यात् क्रीडालोलाः श्रवणपरुषैः गर्जितैः भाययेस्ताः हेमाम्भोजप्रसविसलिलं मानसस्याददानः कुर्वन् कामं क्षणमुखपट प्रीतिमैरावतस्य धुन्वन् कल्पद्रुमकिशलयान् नंसुकानीव वातैः नानाचेष्टैः जलदललितैः निर्विशेषं नगेन्द्रं तस्योत्सङ्गे प्रणयिन इव स्रस्तगङ्गादुकूलां न त्वं दृष्ट्वा न पुनः अलकां यास्यसे क्यामचारिन् यावः काले वहति सलिलोद्गारमुच्चैः विमानाः मुक्ताजालग्रथितमलकं कामिनी वाभ्रवृन्दं मुक्ताजालं ग्रथितमलकं कामिनी वाभ्रवृन्दम। हरिओम। इस तरह से पूर्व में का भाग एक से लेकर के 35 श्लोक और भाग 2 में 35 से लेकर के 67 श्लोक तक आपका पूर्ण हुआ और उत्तर मेघ का भी वाचन जो है पूर्ण हो चुका है। इस तरह से
कालिदास विरचित मेघदूत का जो है संपूर्ण वाचन पूर्ण हुआ। हरिओम। अगले चरण में पुनः लेकर के उपस्थित रहूँगा, तब तक के लिए हरिओम।